अधिकरणे इत्यत्र या सप्तमी सा सा विषय सप्तमी अग्रे आगमिष्यति। सप्तम्याः यः विभागः कृतः वर्तते सः विभागः अग्रे आगमिष्यति। तो विषय सप्तमी अर्थात अधिकरण विषयतायां यस्य अधिकरण संज्ञा जाता तत्र तस्माद् अधिकरणवाचकात् पदात् सप्तम्याः साधुत्वं भवति। अर्थात अन्य काचन विभक्ति न भवति तस्मात् पदात् यस्य पदस्य अधिकरण संज्ञा जाता। अस्मिन् सूत्रे चकारः इति विद्यते। प्रायः एवं व्याख्यानं भवति एषु केषु सूत्रेषु अपि चकार पदस्य उपादानं कृतं वर्तते यद् चकारः अनुक्त समुच्चयार्थः। यह न उक्तः सूत्रेण यह न उक्तः अर्थात यस्मिन् सूत्रे चकारस्य पाठः कृतः वर्तते तस्मिन् सूत्रे यद न उक्तं वर्तते अनुक्तं वर्तते अनुक्तस्य समुच्चयं करोति चकारः। अत्रापि चकारः विद्यते। तो अस्मिन् सूत्रे किम उक्तम? तो अस्मिन् सूत्रे उक्तम जद अधिकरणे सप्तमी विभक्ति भवति। अधिकरणत्वम् उद्दिश्य अनेन सूत्रेण सप्तम्याः साधुत्वम् अनुशास्ति। सप्तम्याः साधुत्वं शासितं निर्णीतं। किन्तु अनुक्तः कः वर्तते? एतद् अनुक्तः तद् कथयति यद् चकारात् दूरांतिकार्थेभ्यः अर्थात दूरांतिक दूर शब्द अंतिक शब्द। तो दूर शब्द समभिव्याहारेपि अंतिक शब्द समभिव्याहारेपि सप्तमी विभक्ति भवति। किंतु भेदः अस्ति। सप्तमे अधिकरणे इत्यनेन या सप्तमी यस्याः सप्तम्याः साधुत्वम् अनुशास्ति सा सप्तमी कारक विभक्ति। किंतु दूर शब्द समभिव्याहारात् दूर शब्द समभिव्याहार कारणात् अथ च अंतिक शब्द समभिव्याहार कारणात् यस्मात् पदात् सप्तमी विभक्ति जाता। यस्मात् पदात् सप्तमी विभक्ति सप्तम्याः विभक्तेः अनुशासनं भवति। सा कारक विभक्ति नास्ति। यतोहि यस्य प्रातिपदिकार्थस्य दूर प्रातिपदिकार्थेन सह संबंधः अथ च अंतिक प्रातिपदिकार्थेन सह संबंधः तत्संबंध प्रतियोगी वाचकाद् एव सप्तमी विभक्ति। अतः चकारेण यस्य समुच्चयः जातः सा सप्तमी कारक सप्तमी नास्ति इति भेदः कृतः वर्तते। अतः अस्य विवरणं लिखति यद अधिकरणे सप्तमी स्यात् चकारात् दूरांतिकार्थेभ्यः दूरांतिकार्थेभ्यः अथ च दूर शब्द समानार्थकः अथवा अंतिक शब्द समानार्थकः यः कश्चन शब्दः तस्मिन् शब्दार्थे यस्य प्रातिपदिकार्थस्य संबंधः तत्संबंध प्रतियोगी वाचकादपि सप्तमी विभक्ति भवति। अस्याः सप्तम्याः विभागत्रयं भवति। अस्याः सप्तम्याः या इयं सप्तमी त्रिधा विभक्ता जाता। ते च विभागाः के सन्ति इति प्रतिपादयितुमाह यत् औपश्लेषिकः वैषयिकः अथ च अभिव्यापकः तिस्रः भेदाः संजाताः सन्ति अस्याः सप्तमी विभक्तेः। तत्र प्रथमः भेदः औपश्लेषिकः, द्वितीयः भेदः वैषयिकः, तृतीयः भेदः अभिव्यापकः। औपश्लेषिकः इत्यस्य किं तात्पर्यम्? उप समीपे श्लेषः संबंधः औपश्लेषिकः। श्लेष शब्दस्य संयोगः अपि अर्थः भवति।
श्लेष शब्द श्लिष आलंगिने इत्यस्मात् धातोः घञ् प्रत्यये कृते सति श्लेषः इति शब्दः निष्पद्यते। श्लेषः संयोगः समीपे, तो उपसमीपे श्लेषः संयोगः, अतः उपश्लेष इति समुदायस्यैव अर्थः भवति संयोगः। संयोग संबंध कारणात् यत्र सप्तमी सा सप्तमी औपश्लेष्य की सप्तमी। यथा यथा कट देवदत्तः कटे सेते अथवा देवदत्तः कटे आस्ते इत्यत्र देवदत्त पदे देवदत्तस्य कटेन सह यह संबंधः सह संबंधः संयोग संबंधः। तो संयोग यत्र व्यापाराश्रयस्य यः व्यापारस्य यः आश्रयः तस् आश्रयस्य यः आश्रयः उभयोः मध्ये यदि संयोग संबंधः भवति चेत तदा औपश्लेषिकात्मिका सप्तमी भवति। या औपश्लेषिकात्मिका सप्तमी इति व्यवह्रियते, व्यवहारः जायते। द्वितीयः पूर्वं च मया उक्तं यद संयोग संबंधात् कुत्रचित् संयोग संबंध कारणेन कुत्रचित् आधारता भवति, क्वचित् च संयोग समवाय संबंध कारणेन आधारता भवति। किंतु यत्र न संयोगः संबंधः न आधारतायाः कारणं न संयोगः संबंधः न वा समवायः संबंधः तत्रापि यदि सप्तमी भवति एवं स्थले या सप्तमी सा सप्तमी विषय सप्तमी। यथा तदेव उक्तं वैषयिकः। वैषयिकः अर्थात देखिए वैषयिकः इत्यनेन विषयेन आगता सप्तमी वैषयिक सप्तमी। विषयेन आगता वैषयिकः अर्थात विषयता संबंध कारणात् विषयतावच्छेदक संबंध कारणात् या सप्तमी आगता सा सप्तमी विषय सप्तमी। उदाहरणेन सुस्पष्टो भविष्यति, उदाहरणेन विषयः स्पष्टः भविष्यति। यथा कश्चन कथयति गुरौ बसति, देवदत्तः गुरौ बसति। तो देवदत्तः गुरौ बसति इत्यत्र किम् अस्ति? किं वासक्रियायाः आश्रयः कः भवति? देवदत्तः। सः तस्य देवदत्तस्य गुरुणा सह किं समवाय संबंधः किं संयोग संबंधः? नास्ति। नास्ति देवदत्तस्य गुरुणा सह संयोग संबंधः न अथवा समवाय संबंधः। तर्हि कः संबंधः अस्ति? तो संबंधः तादृशः अस्ति यद् यथा इंद्रियाणां यानि अस्माकं ज्ञानेन्द्रियाणि सन्ति, पंच ज्ञानेन्द्रियाणि, तानि इंद्रियाणि या तेषाम् इंद्रियाणां विषयः अनादिकालतः एव निर्धारितः। यथा चक्षुरेन्द्रियस्य विषयः रूप इति अनादिकालतः निर्धारितः। चक्षुः रूपमेव गृह्णाति, श्रवणेन्द्रिः शब्दमेव गृह्णाति। इयं योग्यता अनादिकालतः एव निर्धारिता भवति। एवमेव देवदत्तः गुरौ बसति इत्यत्र इदं तु सत्यं यद् गुरुणा सह देवदत्तस्य न संयोग संबंधः न वा समवाय संबंधः, किंतु अनादिकालतः इयं व्यवस्था यद् गुरुत्वं यत्र वर्तते तो गुरुत्वं यद् किंचित् निरूपितमेव, एवमेव शिष्यत्वं यत्र वर्तते तो यद् किंचित् गुरुत्व निरूपितमेव शिष्यत्वं भवति। एवमेव शिष्यत्वं च यत्र वर्तते
गुरुत्वं च यत्र वर्तते तत्र यद्किंचित् शिष्य निरूपितमेव होति। इयं व्यवस्था अनादिकालतः एव प्रचलति। यथा लोके पश्यन्तु, कश्चन कथयति अयं पिता, तो अयं पिता इत्यत्र पितृत्वं कदा आगतं? यदा संततिः जाता। जन्यता निरूपिता जनकता यावद् न भवति तावद् पितृत्व व्यवहारः नैव कर्तुं शक्यते। एवमेव अर्थात पितृत्व व्यवहारस्य संपादकः कः? जन्यः। एवमेव गुरु यस्मिन् जने अयं गुरुः इति व्यवहारः, तस्य गुरुत्व व्यवहारस्य कारणं शिष्यः। शिष्यः कस्य शिष्यः? अस्य गुरोः। तर्हि शिष्यत्व व्यवहारस्य कारणं गुरुः इति अत्र निरूप्य निरूपक भावः, न संयोगः न समवायः। अतः निरूप्य निरूपक भावात्मिका या विषयता, तस्याः विषयतायाः कारणेन अत्र सप्तमी जाता। अतो अत्र विषय सप्तमी। तृतीया च सप्तमी विद्यते अभिव्यापकम्। अभिव्यापक स्थले किं भवति? यथा उदाहरणं पश्यन्तु, तिलेषु तैलं। तैलं तैल इति आधेयः, तिल इति आधारः। किन्तु कश्चनपि जनः एवं न वक्तुं शक्नोति यदि तिलेषु कस्मिन् अंशे तैलः विद्यते, कस्मिन् अंशे तैलं विद्यते। यदि अंशस्य निर्धारणं स्यात् चेत् औपश्लेषिका सप्तमी एव भविष्यति। यतः अंशस्य निर्धारणं नैव भवति, अतः तिलेषु तैलम् इत्यत्र अभिव्याप्य वर्तते। सर्वम् अंशम् अभिव्याप्य वर्तते तैलं तिलेषु। अतः इयं सप्तमी अभिव्यापक सप्तमी। एवं रीत्या सप्तम्याः त्रिधा विभागाः भवन्ति। तदेव उक्तम् औपश्लेषिकः वैषयिकः अभिव्यापकः इति आधारस्त्रिधा। क्रमेण उदाहरणं ददाति। प्रथमम् उदाहरणं दीयते देवदत्तः कटे आस्ते। आस धातोः आस उपवेशने, उपवेशनानुकूलो व्यापारः। यतः व्यापारः उपवेशनञ्च एकत्रैव तिष्ठति, अतः अयं धातुः अकर्मकः। एवञ्च व्यापाराश्रयः कः? देवदत्तः। तस्य देवदत्तस्य आश्रयः कः? कट इति। देवदत्त कटयोर्मध्ये संयोगः एवञ्च कर्तृद्वारा क्रियायाः आधारः जातः कट इति। अतः कट इति प्रातिपदिकस्य अधिकरणत्वात् सप्तमी विभक्तिः। एवं उदाहरणं तु मया व्याख्यातमेव पूर्वं यद् देवदत्तः स्थाल्याम् ओदनं पचति। अनेन आचार्येण स्थाल्यां पचति इति दत्तं। संपूर्णं वाक्यं प्रयोगं करोतु यद् देवदत्तः स्थाल्याम् ओदनं पचति। इदानीं विषय सप्तम्याः उदाहरणं दीयते यद् मोक्षे इच्छा अस्ति। देवदत्तस्य मोक्षे या देवदत्तः मोक्षे इच्छा अस्ति। भवन्तः विचारेन्, इच्छायाः अपि कश्चन स्वरूपः न भवति, मोक्षस्यापि कश्चन स्वरूपः न भवति। मोक्षः अपि अमूर्तः पुण्यरूपः। मोक्षः पुण्यरूपः अमूर्तः। इच्छायाः अपि अमूर्ता एव विद्यते। इच्छा अपि मूर्तिमती न भवति। एवञ्च उभयोः अमूर्तत्वात् अपि च मोक्षं किमस्ति? द्रव्यम्। इच्छा किमस्ति? इच्छा अस्ति गुणः। इच्छा गुणः। 24 गुणेषु इच्छायाः अपि अन्तर्भावः कृतः वर्तते।
एवंच पुण्यरूपस्य मोक्षस्य अमूर्तिमत्वात् इच्छायाः न संयोगः सम्बन्धः भवितुमर्हति न वा समवाय सम्बन्धः भवितुमर्हति। एवंच संयोग संबंध कारणात् यत्र अधिकरणता समवाय संबंध कारणात् वा यत्र अधिकरणता साधिकरणता अत्र न संभवति। अतएव उक्तम अत्र विषयता सप्तमी अतः देवदत्तस्य मोक्ष विषयिणी इच्छा। तो विषय संबंध कारणात् अत्र सप्तमी आगता, अतः अत्र विषय सप्तमी जाता, मोक्ष इच्छा अस्ति। अभिव्यापकस्य उदाहरणं दीयते, सर्वस्मिन् आत्मा अस्ति। अभिव्यापकस्य सर्वस्मिन् आत्मा अस्ति, सर्वेषु जीवेषु आत्मा अस्ति। यतोहि जीव प्राण धारणे यत्र आत्मा न विद्यते तदकृते जीवत्व व्यवहारः एव न भवितुमर्हति। तो सर्वस्मिन् आत्मा अस्ति इत्यत्र कस्मिन् अंशे आत्मा इति व्यवहारः नैव इति निर्धारणं नैव कर्तुं शक्यते। अतः संयोगः न भवितुमर्हति, समवायः न भवितुमर्हति। एवं रीत्यात्र अभिव्यापकः अभिव्यापकात्मिका सप्तमी एवं चात्र सर्वस्मिन् इत्यत्र सप्तमी सर्वपदस्य अधिकरण संज्ञा अधिकरणत्वाच्च सप्तमी विभक्ति जायते। चकारात् यस्य अनुकरणं जातं चकारः यस्य अनुक्तस्य समुच्चयार्थः तस्य उदाहरणं ददाति। इदानीं दूरे वनस्य या वनस्य दूरे अन्तिके वा। तो दूरान्तिकार्थेभ्यः दूरशब्दात् अथ च अन्तिकशब्दादपि सप्तमी विभक्तिः भवति। अतः दूरे वनस्य अन्तिके वनस्य। दूरान्तिकार्थेभ्यः इति विभक्तित्रयेण सह चतस्रः अत्र विभक्तयः फलिताः। कुत्र चतस्रः विभक्तयः फलिताः? अर्थात दूर शब्दात् अथ च अन्तिक शब्दात् चतस्रयः माने चतस्रः विभक्तयः भवन्ति। के काः विभक्तयः भवन्ति इति। तो सप्तमी विभक्ति अथ च तृतीय दूरान्तिकार्थेभ्यः इति त्रयेण कदाचित् तृतीया विभक्तिः अपि भवति, पंचमी विभक्तिः अपि भवति, द्वितीया विभक्तिः अपि भवति। एवं आहत्य दूर शब्दात् अन्तिक शब्दात् च चतस्रः विभक्तयः भवन्ति इति व्याख्यानम् अस्य व्याख्यानं जातं सप्तमे अधिकरणे इत्यस्य। अग्रिमं वार्तिकं विद्यते अक्तस्य इन विषयस्य कर्मणि उपसंख्यानम्। अत्र कश्चन भवति विचारः, सः विचारः अवश्यमेव श्रोतव्यः। यदि एकं सूत्रम् अस्ति इष्टादिभ्यश्च इति। इष्टादिभ्यश्च इति अनेन सूत्रेण इष्टादिगण पठितेभ्यः शब्देभ्यः कर्तर्यर्थे इनि प्रत्ययः विधीयते। एवं सति भवति इष्टि अथ च अधीति। अधीत शब्दस्यापि पाठः इष्टादिगणे कृतः वर्तते। तो अधीत शब्दस्य यतः इष्टादिगणे पाठः कृतः वर्तते अतः अधीत शब्दात् कर्तरि इनि प्रत्ययः भवति इष्टादिभ्यश्च इत्यनेन सूत्रेण। एवं रीत्या प्रयोगः भवति अधीति इति। किन्तु अधीत शब्दे किमस्ति? द अधिपूर्वक इंग अध्ययने अध्ययनार्थक इंग धातोः अधिपूर्वकात् अध्ययनार्थकाद् इंग धातोः कर्मणि अक्ता प्रत्यये कृते सति अथवा कर्मणः अविवक्षायां भावे अक्ता प्रत्यये कृते अधीत इति प्रयोगः। अधीति इति शब्दात्
अधीतम अनेन इत्यस्मिन् विग्रहे इनि प्रत्यय कृते सति अधीति इति शब्दस्य साधुत्वं भवति। अधीति इत्यस्मिन् शब्दे इन प्रत्ययस्य प्रकृतिभूतं यत् प्रातिपदिकम् अधीत इति तद अधीत इत्यत्र यत् क्रियावाचकं पदं तादृश क्रिया निरूपितं कर्मत्वं यत्र विद्यते तस्मात् प्रातिपदिकात् सप्तमी अनेन वार्तिकेन विधीयते। तदेव कथयति अक्तस्य इन विषयस्य कर्मणि उपसंख्यानम कर्मणि सप्तमी उपसंख्यानम कर्तव्यम वक्तव्यम कुत्र वक्तव्यम तो अक्तस्य इन विषयस्य इनः इनो विषयः इन विषयः तस्य इन विषयस्य अक्तस्य इन विषयस्य यत्र यत्र अक्ता प्रत्ययः अक्ता प्रत्ययस्य विषयता अक्ता प्रत्ययः इन विषयकः स्यात् या अक्ता प्रत्ययस्य विषयता इन प्रत्यये स्यात्। तो अक्ता प्रत्ययस्य विषयता कुत्र इन प्रत्यय भवति तो अधीति इति शब्दे भवति। यतो हि अधीत शब्दस्यैव पाठः विद्यते इष्टादिगणे। यदि अधिपूर्वक इंग धातोः अक्ता प्रत्ययः न स्यात् तदा अधीति इति शब्दस्य साधुत्वं न स्यात्। अधीति इति शब्दस्य साधुत्वाभावे तत्र इनि प्रत्ययः नैव भवितुमर्हति। अतः अत्र इनि प्रत्ययस्य विषयता वर्तते अक्ता प्रत्यये अधीत शब्दे। तत्र च अधीतम अनेन इति विग्रहे यदा इनि प्रत्ययः तदा इनि प्रत्ययस्य प्रकृतिभूतः अधीत इति। तत्र अधीत इत्यत्र अधीत इत्यनेन या अध्ययन रूपा क्रिया प्रतीयते तद अध्ययन रूपा क्रियायाः क्रिया निरूपितं यद कर्मत्वं तस्मिन् कर्मणि सप्तमी विभक्तिः भवति। उदाहरणं च दीयते यद अधीति व्याकरणे उक्त कथयति अधीतम अनेनिति विग्रहे इष्टादिभ्यश्च इति कर्तरि इनि प्रत्ययः। तो अध्ययनानुकूल व्यापारः अध्ययन रूपं यद फलं तद फलस्य विषयता संबंधेन आश्रयः भवति व्याकरण इति पदम्। अतः व्याकरण पदस्य कर्म संज्ञा प्राप्ता किंतु तस्मिन् कर्मणि अनेन वार्तिकेन अक्तस्य इनि विषयस्य इति वार्तिकेन सप्तमी विभक्ति क्रियते। अतः व्याकरणे अधीति इति प्रयोगः साधुता